पुण्डरीकपुरमध्यवासिनीं नृत्तराजसहधर्मचारिणीम् अद्रिराजतनयां दिने दिने चिन्तयामि शिवकामसुन्दरीं ब्रह्मविष्णुमुखरामरेडिताम् बाहुपद्मशुकवत्सशोभितां बाहुलेयकळभाननात्मजां चिन्तयामि शिवकामसुन्दरीं वेदशीर्षविनुदात्मवैभवां वाञ्छितार्थफलदानतत्पराम् व्याससूनुमुखतापसार्चितां चिन्तयामि शिवकामसुन्दरीं दिव्यरत्नमणिभूषणाम्बरां देवराजमहिलादिसमृदां दानवारि दयानिधिं छिन्तयामि शिवकामसुन्दरी षोडशार्णपरदेवकामुं पञ्चबाणनिजयोद्भवेक्षणां पारिजाततरुमूलमण्डपां छिन्दयामि शिवकामसुन्दरी विश्वयोनिममलामनुत्तमां वाग्विलासफलदां विचक्षणां वारिवाहसदृशालकाम्बरां चिन्तयामि शिवकामसुन्दरी नन्दिकेशविनुदात्मवैभवां नाम मन्द्रजपकृत्सुखप्रदां नाशहीनपददां नटेश्वरीं चिन्तयामि शिवकामसुन्दरीं सोमसूर्यहृदभुक्त त्रिलोचनां शर्वमोहनकरीं सुदीडितां सत्विवर्गपरमात्मसौख्यदां चिन्तयामि शिवकामसुन्दरीं पुण्डरीकचरणर्षिणाकृतं स्तोत्रमेददखहं पठन्ति पुण्डरीकपुरनायिकाम्बिका यच्छतिष्टमखिलं महेश्वरी पुण्डरीकपुरमध्यवासिनीं <Sessizia> नृत्तराजसहधर्मचारिणीम् अद्रिराजतनयां दिने दिने छिन्दयामि शिवकामसुन्दरी ब्रह्मविष्णुमुखरामरेडितां बाहुपद्मशुकवत्सशोभितां बाहुलेयकळपाननात्मजां छिन्दयामि शिवकामसुन्दरी वेदशीर्षविनुदात्मवैभवां वाञ्छितार्थफलदानतत्परां व्याससूनुमुखतापसार्चितां चिन्तयामि शिवकामसुन्दरी दिव्यरत्नमणिभूषणाम्बरां देवराजमहिलादिसंमृदां दानवारि सहजां दयामिधिं चिन्दयामि शिवकामसुन्दरीम् षोडशार्णपरदेवतामु पञ्चबाणनिचयोद्भवेक्षणां पारिजाततरुमूलमण्डपां चिन्तयामि शिवकामसुन्दरीम् विश्वयोनिममलामनुत्तमां वाग्विलासफलदां विचक्षणाम् वारिवाहसदृशालकाम्बरां चिन्तयामि शिवकामसुन्दरीम् नन्दिकेशविनुदात्मवैभवां नाम मन्त्रजपकृत्सुखप्रदां नाशहीनपददां नटेश्वरीम् चिन्तयामि शिवकामसुन्दरी सोमसूर्यहृदभुक्तृलोचनां शर्वमोहनकरीं सुदीडितां सत्विवर्गपरमात्मसौख्यदां चिन्तयामि शिवकामसुन्दरीम् पुण्डरीकचरणर्षिणा स्तोत्रमेददखहं स्तोत्रमेदखं पठन्ति पुण्डरीकपुरनायिकाम्बिका यच्छतिष्टमखिलं महेश्वरी पुण्डरीकपुरमध्यवासिनी नृतराजसहधर्मचारिणीम् अद्रिराजतनयां दिने दिने चिन्तयामि शिवकामसुन्दरीं ब्रह्मविष्णुमुखरामरेडितां बाहुपद्मशुकवत्सशोभिताम् बाहुलेयकळाननात्मजां चिन्तयामि शिवकामसुन्दरी वेदशीर्षविनुदात्मवैभवां वाञ्छितार्थफलदानतत्परां व्याससूनुमुखतापसार्चिताम् छिन्दयामि शिवकामसुन्दरी दिव्यरत्नमणिभूषणाम्बरां देवराजमहिलादिसमृदां दानवारिसहजां दयामि भीं छिन्दयामि शिवकामसुन्दरीम् षोडशार्णपरदेवतामु मां पञ्चबाणनिजयोद्भवेक्षणां पारिजाततरुमूलमण्डपां चिन्तयामि शिवकामसुन्दरीम् विश्वयोनिममलामनुत्तमाम् वाग्विलासफलदां विचक्षणां वारिवाहसदृशालकाम्बरां चिन्तयामि शिवकामसुन्दरी नन्दिकेशविनुदात्मवैभवां नाम मन्त्रजपकृत्सुखप्रदाम् नाशहीनपददां नटेश्वरीं चिन्तयामि शिवकामसुन्दरीं सोमसूर्यहृदभुक्तृलोचनां शर्वमोहनकरीं सुदीडितां सत्विवर्गपरमात्मसौख्यदाम् चिन्तयामि शिवकामसुन्दरी स्तोत्रमेददखहं स्तोत्रमेदखं पठन्ति पुण्डरीकपुरनायिकाम्बिका यच्छतिष्टमखिलं महेश्वरी